CIET NCERT द्वारा प्रस्तुतम् अस्ति। षष्ठीकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 86। सप्तमः पाठः अतिथि देवो भव। भारतीयसंस्कृतौ अतिथीनां नितरां महत्त्वमस्ति। अतिथि देवो भव इति उपनिषदः वचनमस्ति। अस्माकं देशे न केवलं मनुष्याः अपि तु अन्ये प्राणिनः अपि अतिथिभावेन पूज्यन्ते। अतिथिसेवा पञ्चमहायज्ञेषु अन्तर्भवति। अतिथिदेवो भव इति वचनेन अतिथिसेवायाः भावः सर्वेषु जागरितः भवति। तादृशः कश्चन प्रसङ्गः अत्र पाठे दर्शितः। चित्रे एका बालिका, केचन मार्जारशावकाः च सन्ति। अपरत्र जलस्य पात्रमस्ति। एका चटका पात्रे तिष्ठति, अपरा च आकाशे उड्डयति, जलं पातुं प्रयासं च करोति। सूर्यः अपि प्रभासमानः अस्ति। राधिका एषु दिनेषु कूर्दमाना एव चलति, यतः गृहे नूतनाः अतिथयः सन्ति। ते च विशिष्टाः सन्ति। माता पुत्रौ पुत्र्यौ च मिलित्वा ते तत्र 5 सन्ति। अहोरात्रं तस्याः चिन्ता एकत्र एव गृहस्य छद्याः उपरि। तत्र एव तस्याः मनः अस्ति। कुतूहलम् अस्ति के ते इति। ते न अन्ये काचित् मार्जारी, तस्याः 4 शावकाः च। आम्, ते एव विशिष्टाः अतिथयः। सा तु तेषां नामानि अपि चिन्तितवती। तन्वी, मृद्वी, शबलः, भीमः च इति। पृष्ठसङ्ख्या 87। चित्रे छद्योपरि बालिका अस्ति। एका मार्जारी अपि अस्ति। बालिका तां मार्जारीं क्षीरं पातुम् इच्छति। क्षीरस्य पात्रमपि छद्योपरि अस्ति। पृष्ठसङ्ख्या 87। तन्वी आकृत्या सुन्दरी, मृद्वी स्पर्शेन अतीव कोमला, शबलः चित्रवर्णः, तथा च भीमः किञ्चित् स्थूलः। मार्जारी कदा गच्छति कदा आगच्छति एतत् सर्वमपि राधिका जानाति। सा मार्जार्यै क्षीरं ददाति। मार्जारी पिबति। अनन्तरं सा सधन्यवादं राधिकां पश्यति। किन्तु शावकानां समीपं राधिका गच्छति चेत् मन्दं मन्दं पृष्ठतः आगच्छति। राधिकां दृष्ट्वा शावकाः भीताः न भवन्ति। पितामही राधिकायाः कार्यकलापान् दृष्ट्वा हसति। चित्रे पितामही छद्योपरि तिष्ठति। बालिका तां हस्तौ गृह्णाति, स्नेहयति च। फलस्य पात्रमपि समीपमेव अस्ति। सा राधिकां वदति, राधिके, अतिथयः कदा आगच्छन्ति इति न जानीमः, किन्तु यदा ते अत्र आगच्छन्ति तदा तेषाम् एतादृशी सेवा करणीया। राधिका पितामह्याः कण्ठं परितः मालाम् इव हस्तौ स्थापयन्ती पृच्छति, अस्तु करोमि, किन्तु किमर्थम्? मातामही वदति, अतिथि देवो भव, अर्थात् अतिथिः अस्माकं देवः अस्ति इति चिन्तयतु। तस्य आदरेण सेवां करोतु। राधिका आदिनं मन्त्रम् इव वारं वारं वदति, अतिथि देवो भव, अतिथि देवो भव। चित्रे बालिका मग्ना अस्ति। मार्जारशावकः मार्जारी च पार्श्वे क्रीडन्ति। अनन्तरं सा तन्वीं, मृद्वीं, शबलं, भीमं च वात्सल्येन वदति, जानन्ति किम्? अतिथि देवो भव। भवन्तः अपि वदन्तु, अतिथि देवो भव। पृष्ठसङ्ख्या 88। वयं शब्दार्थान् जानीमः। तालिका शब्दः अर्थः हिन्दी अंग्रेजी मातृभाषया अर्थं लिखन्तु। कूर्दमाना उच्छलनं कुर्वती, कूदती हुई, जम्पिंग रिक्तस्थानं। नूतनाः नवीनाः नये न्यू रिक्तस्थानं। मिलित्वा सम्मिल्य मिलकर टुगेदर रिक्तस्थानम्। अहोरात्रम् अहर्निशं दिनरात् डे एंड नाइट रिक्तस्थानं। छद्याः उपरि गृहस्य उपरितने भागे
छत के ऊपर, ऑन द रूफ, रिक्तस्थानम्। शावकाः, मार्जारस्य शिशवः, बिल्ली के बच्चे, किटन, रिक्तस्थानम्। मंदम मंदम, शनैः शनैः, धीरे धीरे, स्लोली, रिक्तस्थानम्। पृष्ठतः, पृष्ठभागतः, पीछे पीछे, फ्रॉम द बैक, रिक्तस्थानम्। कार्यकलापान, गतिविधीन, गतिविधियों को, एक्टिविटीज, रिक्तस्थानम्। दृष्ट्वा, अवलोक्य, देखकर, हैविंग सीन, रिक्तस्थानम्। एतादृशाः, एतैः समानाः, इस तरह के, लाइक दीज, रिक्तस्थानम्। स्थापयन्ती, स्थापनं कुर्वती, डालती हुई, पुटिंग, रिक्तस्थानम्। किमर्थम, किम निमित्तम, क्यों, अथवा किस लिए, वाय, रिक्तस्थानम्। आदिनम, संपूर्णम दिनम, दिन भर, होल डे, रिक्तस्थानम्। वारं वारं, पुनः पुनः, बार बार, अगेन एंड अगेन, रिक्तस्थानम्। वयम् अभ्यासं कुर्मः। संख्या 1। पाठस्य आधारेण अधोलिखितानां प्रश्नानाम् उत्तराणि एकपदेन लिखन्तु। क. राधिका कथं चलति स्म? ख. गृहे कति अतिथयः सन्ति? ग. कां दृष्ट्वा शावकाः भीताः न भवन्ति? घ. मार्जार्याः कति शावकाः? ङ. राधिका मार्जार्यै किं ददाति? च. चित्रवर्णः कः अस्ति? पृष्ठ संख्या 89। संख्या 2। पाठस्य आधारेण अधोलिखितानां प्रश्नानाम् उत्तराणि पूर्णवाक्येन लिखन्तु। क. मार्जारीशावकानां नामानि कानि? ख. राधिका मार्जारीशावकान् किं पाठयति? विशिष्टाः अतिथयः के? घ. पितामही राधिकां किं वदति? ङ. मार्जारी कदा राधिकायाः पृष्ठतः गच्छति? च. मार्जार्याः शावकाः कीदृशाः सन्ति? संख्या 3। अधोलिखितानां वाक्यानां प्रश्नसूचकवाक्यानि लिखन्तु। यथा लेखनी अत्र अस्ति। उदाहरणं लेखनी कुत्र अस्ति? प्रश्नचिह्नं। क. वृक्षः तत्र अस्ति। रिक्तस्थानं। ख. देवालयः अन्यत्र अस्ति। रिक्तस्थानं। ग. वायुः सर्वत्र अस्ति। रिक्तस्थानं। घ. बालकाः एकत्र तिष्ठन्ति। रिक्तस्थानं। ङ. माता अत्र अस्ति। रिक्तस्थानं। सर्वे प्रश्नाः आत्मना पूरणीयाः। संख्या 4। उत्पीठिकायां किम् अस्ति, किं नास्ति इति चित्रं दृष्ट्वा लिखन्तु। यथा उत्पीठिकायां पुस्तकमस्ति, उत्पीठिकायां घटी नास्ति। एकस्मिन् चित्रे एका उत्पीठिका अस्ति, तत्र सङ्गणकमस्ति, पुस्तकमस्ति, कन्दुकमस्ति, जलस्य पात्रमस्ति, स्यूतकं च अस्ति। कोष्ठकं, पुस्तकं, घटी, लेखनी, चषकः, कूपी, स्यूतः, सङ्गणकं, वृक्षः, फलं, कन्दुकः। पृष्ठ संख्या 90। संख्या 5। रेखाचित्रं दृष्ट्वा उदाहरणानुसारं वाक्यानि लिखन्तु। यथा मार्जारः कुत्र अस्ति? मार्जारः अत्र अस्ति। सेवकः कुत्र अस्ति? सेवकः तत्र अस्ति। रेखाचित्रं मध्यभागे कुत्र? एकस्मिन् तालिकायाम् अत्र, अत्र, छात्रः, मार्जारः, काकः, दीपकः, घटः, सुधाखण्डः, शिक्षकः, बालिका, लेखनी, माला। तत्र सेवकः, विद्यालयः, गायकः, घटी, फलं, गृहं, वाटिका, हरिणः, अजः, मूषकः। सर्वत्र प्रकाशः, परमेश्वरः, ज्ञानम्, आकाशः, अणवः, प्रकृतिः, पुष्पाणि, वायुः, प्रेम। एकत्र बालकः, मयूरः, मित्रं, पुत्रः, महिला, सेविका, चटका, दोला। उदाहरण पुरस्सरं वाक्यानि आत्मना लिखन्तु। संख्या 6। भोजनशालायां किं किम् अस्ति इति पञ्चभिः वाक्यैः लिखन्तु। यथा भोजनशालायां पाचकः अस्ति। कोष्ठकं सूचकपदानि पाचकः,
पात्रं, तण्डुलाः, शाकानि, अग्निः, जलम्। वाक्यानि आत्मना लिखन्तु। संख्या 7। अधोलिखितेभ्यः वाक्येभ्यः अव्ययपदानि चित्वा लिखन्तु। क. अमितः गृहात् बहिः गच्छति। रिक्तस्थानं। ख. एकः वानरः वृक्षस्य उपरि तिष्ठति। रिक्तस्थानं। ग. सः फलानि अधः क्षिपति। रिक्तस्थानं। घ. तत्र एकः बिडालः अस्ति। रिक्तस्थानं। ङ. बिडालः गृहस्य अन्तः प्रविशति। रिक्तस्थानं। सर्वाणि रिक्तस्थानानि आत्मना पूरणीयानि। पृष्ठसङ्ख्या 91। संख्या 8। उदाहरणानुसारं कः कुत्र अस्ति, कुत्र नास्ति इति लिखन्तु। यथा तालिका सिंहः वने कार्यालये। उदाहरणं सिंहः वने अस्ति, कार्यालये नास्ति। छात्रः आकाशे विद्यालये। उदाहरणं छात्रः आकाशे नास्ति, छात्रः विद्यालये अस्ति। इत्थमेव मत्स्यः समुद्रे वृक्षे। रिक्तस्थानं। मधुरता लड्डुके कषाये। रिक्तस्थानं। उष्णता सूर्ये चन्द्रे। रिक्तस्थानं। वानरः नद्यां वृक्षे। रिक्तस्थानं। नौका जले पर्वते। रिक्तस्थानं। अज्ञानं पण्डिते मूर्खे। रिक्तस्थानं। चन्द्रः अमावास्यायां पूर्णिमायां। रिक्तस्थानं। अवकाशः सोमवासरे रविवासरे। रिक्तस्थानम्। उदाहरणपुरस्सरं सर्वाणि रिक्तस्थानानि आत्मना पूरणीयानि। योग्यताविस्तरः। संख्या 1। एतद् गीतं सर्वेपि मिलित्वा पठन्तु आलपन्तु च। मार्जाल रे मार्जाल कुत्र गतोऽसि त्वम्, अत्रैवास्मि आगतोऽस्मि राजगृहादेवम्। मार्जाल रे मार्जाल कुत्र गतोऽसि त्वम्, अत्रैवास्मि आगतोऽस्मि राजगृहादेवम्। मार्जाल रे मार्जाल किं दृष्टं तत्र, तावद्दीर्घः मूषकपुत्रः न हि दृष्टो अन्यत्र। मार्जाल रे मार्जाल किं दृष्टं तत्र, तावद्दीर्घः मूषकपुत्रः न हि दृष्टो अन्यत्र। पृष्ठसङ्ख्या 92। संख्या 2। पाठे स्थूलाक्षरैः लिखिताः शब्दाः अव्ययपदानि सन्ति। अत्र इति अव्ययं परिशीलयामः। अत्र बालकः अस्ति, अत्र बालकाः सन्ति। द्वयोः वाक्ययोः अत्र इति पदे वचनभेदः नास्ति। अत्र गायिका गायति, अत्र गायकः गायति। द्वयोः वाक्ययोः अत्र इति पदे लिङ्गभेदः नास्ति। अत्र सुधाखण्डेन लेखनं भवति, अत्र गृहेषु स्वच्छता भवति। द्वयोः वाक्ययोः अत्र इति पदे विभक्तिभेदः नास्ति। संख्या 3। अव्ययलक्षणं सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्यव्येति तदव्ययम्। अव्ययपदेषु वचनभेदः विभक्तिभेदः लिङ्गभेदः च न भवति। एतानि अव्ययपदानि सर्वदा समानरूपेण वाक्ये भवन्ति। संख्या 4। निम्नलिखितानि वाक्यानि सावधानं पठन्तु लिखन्तु च। बिन्दु 1। छात्रः अत्र अस्ति। बिन्दु 2। क्रीडाङ्गणं तत्र अस्ति। बिन्दु 3। कन्दुकः कुत्र अस्ति। बिन्दु 4। नगरम् अन्यत्र अस्ति। बिन्दु 5। परमेश्वरः सर्वत्र अस्ति। बिन्दु 6। भोजनम् अत्र नास्ति। पृष्ठसङ्ख्या 93। परियोजना कार्यम्। संख्या 1। पाठे मार्जारशावकानां नामानि पश्यन्तु। तेषां नामकरणे राधिकायाः किं चिन्तनम् आसीत्, तदनुसारं स्वनामधेये किम् उद्देश्यं स्यात् इति विमर्शं कुर्वन्तु। संख्या 2। विद्यालयपरिसरे किम् अस्ति किं नास्ति इति लिखन्तु, कक्षायां च श्रावयन्तु। बिडालः कुत्र अस्ति? चित्रे एका उत्पीठिका अस्ति। बिडालः तस्य उपरि तिष्ठति। उपरि। चित्रे एका उत्पीठिका अस्ति। बिडालः तस्य अधोभागे स्वपिति। अधः।
चित्रे एका उत्पीठिका अस्ति, बिडालः तस्य कोणभागे तिष्ठति, कोणे। चित्रे बिडालः आसन्दे तिष्ठति, तस्य केन्द्रभागे अस्ति, केन्द्रे। चित्रे एका पेटिका अस्ति, तस्य समीपे बिडालः अस्ति, समीपे। चित्रे एका पेटिका अस्ति, बिडालः तस्य दूरभागे स्थितः, दूरे। चित्रे एका पेटिका अस्ति, तस्य अन्तभागे बिडालः तिष्ठति, अन्तः। चित्रे एका पेटिका अस्ति, बिडालः तस्य बहिर्भागे अस्ति, बहिः। चित्रे एकं कन्दुकम् अस्ति, तस्य समक्षं बिडालः अस्ति, पुरतः। चित्रे एकं कन्दुकम् अस्ति, बिडालः कन्दुकस्य पृष्ठभागे अस्ति, पृष्ठतः। चित्रे एकः बालकः अस्ति, तस्य दक्षिणभागे बिडालः अस्ति, दक्षिणतः। चित्रे एकः बालकः अस्ति, तस्य वामभागे बिडालः अस्ति, वामतः। रिपीट। सप्तमः पाठः समाप्तः। शृण्वन्तः आसन् षष्ठीकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः डॉक्टर चंचल कुमारी, ध्वन्याङ्कनं मंजू कुमारी, निर्माणसहयोगः कुसुमलता, निर्देशनम् एवं निर्माणं विमलेश चौधरी, एवञ्च प्रस्तुतिः CIET NCERT, नवदेहली, भारतम्।